शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुकसुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान्तिलोके चक्रे वशेषः तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशादितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं साद्वादशाहमचरत्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यं मरीक्षणमिति प्रपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो अविधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमविवर्षति पुष्पवर्षैः हर्षकुले सुरगणे तुदतूर्यघोषे बद्धाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पठितमं वटरूपमाधाः तावत् प्रजापतिमुखैरुपनेयमौञ्जी दण्डाजिनाक्षवलयाधिभिरर्च्यमानः देदीप्यमानवपुरीशकुटाग्निकार्यः त्वं प्राश्चिता परिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचितगौरवं प्राके दुरावृण्वतेव धरणीं तलयन्नयासीः छत्रं परोष्पजरणार्थविवादधानः दण्डं च दानवजनेषु सन्निधातुम् तां नन्मदोत्तरतटे हयमेधशालाम् आसे ऋष्यत्वैरुचा तवरुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत्कुमारः योगीनि कोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः स्वां रम्यरूपमसुरपुलकावृताङ्गः भक्त्या समेत्य सुकृते परिनिज्य पादौ तत्तोऽयमन्वद्धुतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया कृतभिर्द्विजेषु विश्वासतोऽनुतरिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोऽभिलाल्यं सत्वं विभो गुरुपुरालय पालयेथाः।